अमृत भारती वैभवं संस्कृत सप्ताहं सौहार्द भावैः आचरितुं समुत्सुकेभ्यः सर्वेभ्यः शुभकामना सहितं नमो वाक पुरस्सरम् अभिवादये अहं सुनीलः जोशी। अहं ऋचा अपि सर्वेभ्यः संस्कृत प्रेमी जनेभ्यः अवसरे एतस्मिन् अभिनन्दनपूर्वकम् अभिवादयामि। ऋचे जानासि किल श्रावणी पूर्णिमायां यथा चंद्रमसः कौमुदी जागतिकान् आनन्दयति तथैव संस्कृत दिनम् अपि संस्कृत प्रेमी जनमनांसि प्रफुल्लयति। सत्यं ब्रवीति भवान्। एतदेव कारणं यत् संस्कृत सेविनः प्रेमिणः च संस्कृत सप्ताहं संस्कृत पक्षं संस्कृत मासं वा सर्वतो भावेन प्रफुल्ल मनसा देशे विदेशे च सर्वत्र आमानयन्ति। ऋचे जानासि किल श्रावणी पूर्णिमायां यथा चंद्रमसः कौमुदी जागतिकान् आनन्दयति तथैव संस्कृत दिनम् अपि संस्कृत प्रेमी जनमनांसि प्रफुल्लयति। ऋचे सुभाषितमयी एषा सनातनी भाषा गुणगणमणिरम्या सुसौम्या सती जीवझंकृतिं भव्य संस्कृतिं दिव्य संस्कृतिं परम विस्तृतिं च प्रसारयति सन्ततम्। अहो कियत् समुचितं समुदीरितं ब्रूते भवान्। अद्यतनं ऋग्वेदीयं सुभाषितमपि दुर्नीति विनाशकं चित्त विकासकं ज्ञान प्रसारकं च अस्ति इत्थम्। त्रातारो देवा अधिवोचतानु मानो निद्राईशतमोत जल्पेः वयं सोमस्य विश्वः प्रियासः सुविरासो विदथमावदेम। आलस्य एवं अनर्गल वार्तालाप से दूर रहकर सार्थक कार्यों में स्वयं को व्यस्त रखा जाना चाहिए तथा बुरी प्रवृत्तियों से दूर रहकर संस्कारी पीढ़ी के साथ ही ज्ञान की सर्वत्र चर्चा की जानी चाहिए। To be saved from laziness and useless talk, one should always be busy. Let us keep away from bad tendencies, give birth to excellent children, and let our knowledge be discussed everywhere. प्रिय प्रेक्षकाः, संस्कृत सेविनः प्रेमिणः च संस्कृत सप्ताहं संस्कृत पक्षं संस्कृत मासं वा सर्वतो भावेन प्रफुल्ल मनसा देशे विदेशे च सर्वत्र आमानयन्ति। प्रधानमंत्री नरेंद्र मोदी बर्मिंघम राष्ट्रमंडल क्रीडासु प्रतिभागी भारतीय दलेन सह मेलनं कृतवान्। ध्यातव्यमेतत् यत् राष्ट्रमंडल क्रीडासु भारतेन 22 स्वर्णपदकानि समेत्य 61 पदकानि अर्जितानि आसन्। तावत् प्रधानमन्त्रिणा उक्तं निखिलः अपि देशः स्वीय क्रीडकदलीयाः उपलब्धिः सगर्वं प्रशंसति। जगदीप धनखड़ देशस्य 14 उपराष्ट्रपतिरूपेण शपथं गृहीतवान्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः नवनिर्वाचितम् उपराष्ट्रपतिं पदगोपनीयता सम्बद्धं शपथवचनं ग्राहितवती। शपथग्रहण समारोहे प्रधानमन्त्रिणं नरेन्द्र मोदिनं समेत्य अनेके केन्द्रीयमन्त्रिणः नेतारः च उपस्थिताः आसन्। नीतीश कुमारः बिहारे पुनः मुख्यमन्त्रिपदस्य शपथं गृहीतवान्। तेन सह तेजस्वी यादवः उपमुख्यमन्त्रिपदस्य शपथं गृहीतवान्। नीतीशद्वारा संयुतिविच्छेद प्रकरणम् उद्दिश्य पटनायां भाजपा इत्येतस्य दलस्य नेतारः विश्वासघातदिवसम् आचरितवन्तः। तैः उक्तं नीतीशः जनादेशस्य विरोधं कृतवान् इति। न्यायाधीशः उदयोमेश ललितः भारतस्य 49 मुख्यन्यायाधीशः भविष्यति। सः साम्प्रतिक मुख्यन्यायाधीशस्य NV रमणस्य स्थानं ग्रहीष्यति। तावत् उदयोमेश ललितस्य नियुक्तेः ऑगस्ट मासिकात् 27 दिनाङ्कात् प्रभाविनी भविष्यति। प्रधानमन्त्रिणः आवासे अद्य हर घर तिरंगा अर्थात् प्रतिगृहं त्रिवर्णध्वजः इत्येतस्य अभियानस्य प्रतिदर्शः दृष्टिं गतः। अत्र प्रधानमन्त्री रक्षाबन्धन पर्व समाचर्य सर्वाभ्यः बालाभ्यः त्रिवर्णध्वजान् प्रदत्तवान्। तेन उक्तं स्वतन्त्रतायाः अमृतमहोत्सवस्य विशिष्टावसरे अभियानमेतत् स्वनयेन स्वविशेषं ताः आचरन्तु इति। उज्जैनस्य विश्वप्रसिद्धे श्री महाकालेश्वर ज्योतिर्लिंग मंदिरे श्रावण पूर्णिमायां रक्षाबंधन पर्वणि च भस्मारात्रिकस्य अनन्तरं प्रप्रथमं भगवते महाकालाय रक्षासूत्रं सुबद्धतां गतम्। प्रातः भस्मारात्रिके पूजक परिवारेण निर्मितं रक्षासूत्रं राजाधिराजाय समर्पितं गतम्।
भारतीय मूललेखकः सलमान रुश्दी तत्र न्यूयॉर्क नगरे प्राणघातकाक्रमणं प्रत्यक्षीकृतवान्। एतत् प्राणघातकाक्रमणं तदा जातं यदा सः जीवत्कार्यक्रमे साक्षात्कारे व्यस्तः आसीत्। आक्रान्तारः तावत् निगडिताः। एष सलमान रुश्दी सैटनिक वर्सेस् मिडनाइट्स चिल्ड्रन इत्येतत् सदृशानाम् अनेकेषां पुस्तकानां लेखकः इति तु प्रसिद्धम्। संयुक्त राज्य अमेरिकायां सेमीकण्डक्टर इत्येतस्य उत्पादनं प्रवर्धयितुं राष्ट्रपतिः जो बाइडेन इत्येषः ऐतिहासिक विधेयके हस्ताक्षरं कृतवान्। एतत् विधेयकं सेमीकण्डक्टर इत्येतस्य उत्पादने अनुसन्धाने च सम्मिलितेभ्यः समवायेभ्यः प्रायः $53 बिलियन मितम् अनुदानराशिं प्रदास्यति। चेन्नई नगरे 44 शत्रुञ्जयोलिम्पियाड् समायोजनस्य भव्य समापनं जातम्। अत्र हि भारतेन 2 कांस्यपदके विजिते। सह एव उज्बेकिस्तानेन मुक्ते वर्गे 1 स्वर्णपदकं विजितम्। महिला वर्गे यूक्रेन देशः सर्वाधिकान् अङ्कान् प्राप्य स्वर्णपदकं विजितवान्। ऋचे ऋग्वेदीयेन एतेन सुभाषितमुखेन स्मर्यन्ते मदीयानि हृदयो विभासनानि गुरुकुलीयाध्ययन क्षणानि। भवान् तु राजधानी वास्तव्यः। किम् अधुना अपि प्रचलति सजीवा गुरुकुल संस्कृतिः अत्र दिल्ल्यामेव? अनभिज्ञा अहं मन्ये अस्मत्सु वीक्षकाः च। एवमेव ऋचे दिल्ली स्थितेन श्री विश्वनाथ संन्यासाश्रमेण संरक्षितः 64 वर्ष पुरातनः श्री विश्वनाथ संस्कृत महाविद्यालयः अधुना अपि सुशोभते गुरुकुलीय संस्कृत शिक्षणे। अहो, विज्ञाय हर्ष प्रकर्षम् अनुभवामि। संस्कृत सप्ताह चरणस्य सन्दर्भे सविशेषम्। ऋचे हर्षोत्कर्षः यत् पूर्वमध्यमा कक्षातः आचार्य कक्षा पर्यन्तम् अत्र ब्रह्मचारिणः पठन्ति नव्यव्याकरण साहित्य वेदान्तादीनि शास्त्राणि अहर्निशम्। प्रिय प्रेक्षकाः, तावत् जानीमः संस्कृतस्य मूलं यत् सहस्राब्दतः गुरुकुलः अस्ति परिपोषितम् एतेन विशेषवृत्तं माध्यमेन। शिक्षायाः प्राचीन संस्थानं श्री विश्वनाथ संस्कृत महाविद्यालयः राजधान्यां नवदिल्ल्यां स्थितात् दिल्ली विश्वविद्यालयात् केवलं 3 किलोमीटर अन्तराले एव विराजते, यत्र गत 6 वर्षेभ्यः अपि प्राक्कालाद् अनवरतं गुरुकुलपद्धत्या भारतीय दिव्य ज्ञानं प्रसार्यते। एतस्मिन् विद्यालये दिवसारम्भः वेदानां मन्त्रोच्चारैः भवति। गुरुकुलस्य प्राचीन भारतीय पद्धत्या अत्र अध्यापनं भवति। सम्पूर्ण भारतात् अत्र छात्राः अध्ययनार्थम् आगच्छन्ति, छात्रावासे निवसन्ति, आचार्याणां सान्निध्ये वेद व्याकरण साहित्यादि विषयाणां शिक्षां गृह्णन्ति। या उपास्या इति जाते अनचिच्याति सूत्रेण धकारस्य द्वित्वम् प्रत्याहार संबंधे इ उ ऋ ऋ इति 4 वर्णाः ज्ञायन्ते। अस्माकं विद्यालयः प्राचीनतमः वर्तते। प्रायेण 60 वर्षाणि मितानि व्यतीतानि यावत् विद्यालयस्य आरम्भः सञ्जातः आसीत्। अस्माकं विद्यालये संस्कार उपेता शिक्षा देयमाना वर्तते। अहमत्र वेदांत विभागाध्यक्षत्वेन सेवां ददामि। नैकिषः विद्यार्थिनः प्रायेण 50 मिताः विद्यार्थिनः वर्तन्ते। ते तु अति संस्कार उपेताः अनुशिष्टाः वर्तन्ते। अध्ययनेन सह अत्र विद्यार्थिनः कठोरानुशासनस्य आध्यात्मिकजीवनस्य च प्रशिक्षणं प्राप्नुवन्ति। नमो नमः। अहं मयङ्कः। श्री विश्वनाथ महाविद्यालये मया 7 वर्षाणि व्यतीतानि। इत्युक्ते शास्त्रे 3 वर्षस्य अहं छात्रा इदानीं। मम नाम विपिन शर्मा।
गुरुकुलस्य वातावरणं शोभनं भवति। बाल्यकालात् एव अत्र छात्राणाम् अध्ययनं प्रारभ्यते। शिक्षकाः अपि अत्र उत्तमरीत्या पाठयन्ति। गुरुकुलजीवनम् आनन्दमयं भवति। शास्त्रज्ञानेन सह धार्मिककर्मकाण्डादि विषयान् अधिगच्छन्ति। राजधान्यां देहल्यां स्थितः वर्तते श्री विश्वनाथ संस्कृत महाविद्यालयः, यत्र प्राचीनभारतीयज्ञानपरम्परायाः वैदिकपरम्परायाः च पोषणं भवति। अत्र छात्राः शिक्षकाश्च पूर्णतया संस्कृतेन अध्ययनाध्यापने संलग्नाः सन्ति। श्री विश्वनाथ संस्कृत महाविद्यालयतः नीतीश भारद्वाजः, वार्तावलीवृत्तं टीटी न्यूज़। संस्कृत सप्ताहमालक्ष्य गुरुकुलीयम् एतद्वृत्तं मन्ये अस्मद्दर्शकान् भारत गौरवं प्रति अभिमुखीकरोति। निश्चयेन यदि किशोराः किशोर्यश्च गुरुकुलीय जीवनेन सह परिचिताः सन्ति, तथैव ते भारतीयशास्त्राणि, मूल्यानि, परम्पराश्च ज्ञातुं समर्थाः, भारतसुकीर्तिं च अधिविश्वं प्रसारणक्षमाः। सत्यं, भारतवर्षस्य अद्वितीय सांस्कृतिक मेधा गुरुकुलेषु सुजीवति। ऋचे न केवलं सांस्कृतिकी मेधा अपितु वैज्ञानिकी अपि। संस्कृतशास्त्राणि विज्ञानोपज्ञानसम्मतानि। अधुना अग्रे सरामः वयं त्रिज्या प्रभागं प्रति। ऋचे सत्यं प्रतिपादयति भवान्। प्रिय प्रेक्षकाः, अद्य वयम् एतादृशेन प्रथितेन भारतीय वैज्ञानिकेन सह भवतां भवतीनां च परिचयं कारयामः, येन भारतललाटं सदा हि उत्तुङ्गं कृतम्। दर्शकाः, त्रिज्या प्रभागीये साक्षात्कारे एषः पद्मभूषण विभूषितः नम्बी नारायणन् वर्यः, प्रसिद्धः अंतरिक्ष वैज्ञानिकः, वार्तावली शोभां विवर्धयति स्वकीय संवाद माध्यमेन इत्थम्। अंतरिक्षक्षेत्रे भारतं विश्वस्य महाशक्तित्वेन विनिर्माण प्रक्रियायाम् अग्रगण्यः अस्ति सुप्रसिद्धः प्रक्षेपास्त्रवैज्ञानिकः डॉक्टर एस् नम्बी नारायण वर्यः, येन नैकाः उपलब्धयः अधिगताः। अनेन स्वदेशे निर्मितस्य प्रक्षेपास्त्रस्य PSLV इत्यस्य कृते सुप्रथितविकासयन्त्रस्य विनिर्माणं कृतम्, यस्य प्रयोगं विधाय भारतेन देशे विदेशेषु च नैके उपग्रहाः सफलतया प्रक्षेपिताः। न हि केवलम् एतदेव, प्रत्युत अत्याधुनिके क्रायोजेनिक इंजन विनिर्माणे अपि नारायणन् वर्यः महत्वपूर्णां भूमिकां निभालितवान्। पद्मभूषण विभूषितस्य डॉक्टर नम्बी नारायणन् वर्यस्य योगदानं देशः सदा सर्वदा च स्मरिष्यति। प्रिय दर्शकाः, अद्य अस्माभिः सह विद्यते अंतरिक्ष प्रौद्योगिकी क्षेत्रे भारतीय अंतरिक्ष भाग्य रूपान्तरकः रॉकेट इति प्रक्षेपास्त्र वैज्ञानिकः डॉक्टर एस् नम्बी नारायण महाभागः। नमस्कारः महोदय, वार्तावल्यां भवतः हार्दिकं स्वागतमस्तु। थैंक यू। वयं जानीमः यत् प्रक्षेपास्त्र प्रविधि क्षेत्रे भारतं शीर्षस्थानं प्राप्नुयात् इति भवतः लक्ष्यं वर्तते। परञ्च दर्शकानां कृते वयं भवतः प्रारम्भिकजीवनविषये ज्ञातुम् इच्छामः यत् बाल्यकालादेव भवान् रॉकेट इति प्रक्षेपास्त्रवैज्ञानिकः भवितुम् इच्छति स्म, वा न वा? No, actually, as a child, I never knew even what is rocket. But like any other child, one will watch what is flying. So I was actually developing some interest on the aircrafts. As we grew,
you got into engineering, and then in engineering I chose mechanical engineering, and there again I chose an aerofoil shape axial flow compressor as my project, which was the closest to the aircraft technology. And after I passed out of my engineering, I found the project was so interesting, so I started reading more on the rockets. That is how my interest in rocket got into the picture. महोदय, विकासयन्त्रस्य गाथा अत्यन्त रोमाञ्चकारी वर्तते। वयं ज्ञातुम् इच्छामः यत् फ्रान्स् देशात् प्रौद्योगिकीम् आनेतुं कीदृशं काठिन्यं भवता अनुभूतम्। यन्त्रमिदम् अस्माकं वाहकव्यवस्थायां कथं परिवर्तनं विधास्यति। सम्प्रति विकासयन्त्रं प्रयोगे अस्ति न वा? Yeah, it is actually used in almost all our missions. We have launched so far 53 launches using PSLVs and GSLVs, and all the mission used the Vikas engine. Of course, you know the very famous Chandrayaan and Mangalyaan missions, they also used Vikas engine. It was a joint development. We went there and we joined with the company. We were working there. This engine was not available at that time. So we jointly developed this engine. That is how you get to know the know-whys rather than not only the know-hows. So otherwise you won't be having this technology. So I just wanted to make the record clear that it was a joint development. For example, you know, you have everything in an aircraft in your country. You have the bolt, nut details. After something like about 10,000, 20,000 hours of flight, you strip the entire aircraft. Then what you do is you reassemble it. At that time you have the drawings, you have the parts, you have the procedure, you have the know-how. So all you have to do is assemble it back as per the know-how procedure. And then you fly it. देशान्तरात् श्रेष्ठ प्रविधिम् आनेतुं भवतः कृतसङ्कल्प प्रयास विषयेषु सर्वे जानन्त्येव। अपि च लिक्विड प्रपल्शन प्रविधि इति एतस्य भारते समानयन यात्रा कीदृशी आसीत्? Actually, when we started this liquid propulsion system, there was nothing called a liquid propulsion system in India. I mean in ISRO. But you had the solid propulsion technology. We were using this Aravangadu propellant, which is a solid SUK propellant they call it. It was an extruded propellant, but one would have to understand what is liquid propulsion. Liquid propulsion means that we are using the oxidizer and fuel in the form of liquid. So then you ignite it. In both the solid and liquid, the technology is same. You burn the propellant and then expand the gas through a nozzle. Then you get the required thrust to go up. Now in India, the liquid propulsion was not possible in the sense that you didn't have the propellants, you didn't have the technology, you didn't have the materials to handle it. So when we started it, we started at a lowest level, and then we got into some kind of some 600 kg thrust, which is a very small thrust. I happened to fly that rocket first. It was a successful flight. We made only 2 flights. Then we wanted to go up, but then we didn't have the funds, or we didn't have the approval, we didn't have the project, we didn't have the personnel. Nothing is available. So we went to a 3-ton engine, which was 3 tons thrust. This was used actually, this 3 ton was borrowed from the SAM missile, the Russian missile. So we thought we will develop something, it can be of some use to the country. We had a lot of problems in developing the 3-ton, and in the flight also it failed. So that is how the liquid propulsion system started. अंतरिक्षे भारतस्य भविष्यं कथमस्ति?
विशेषरूपेण अन्तरिक्षे सोमे मङ्गले च भविष्ये मानवीययात्रा समर्थानां प्रक्षेपकयानानां निर्माणे भारतस्य भविष्यविषये अस्माकं दर्शकान् बोधयतु। To my knowledge, we have planned very well for the satellite launching. We know that we have to launch a 4-tonner, and we have successfully done. And we have planned for almost all the boosters and the rockets required for it. But I don't think that we have planned well for the outer space related work. Yes, we had Chandrayaan, Mangalyaan. These are some kind of, shall I say, experimental work with the available rockets you had, used it. But on the other hand, if you really want to do an outer space mission, like the moon landing mission and then the Gaganyaan and even travel to Mars and stuff like that, I think you need a detailed planning. In future, your question if it is for future, yes, somebody has to plan it. It has to be a sequential manner. You don't do things haphazard. You should have a goal set for that. You work towards that goal in step by step. So that way, I think it has a fantastic future, and you have to plan it and you have to execute it. महोदय, देशे ज्ञानवृद्धः भवान्, देशस्य युवभ्यः भवान् कीदृक् सन्देशान् प्रदास्यति? What I would like to do the youngsters particularly, because they are not yet polluted in their mind, they are youngsters. So what I feel is that today's younger generations are really smarter. These external forces were acting on us, parental, teachers and society. Now today's youngsters are having more freedom to think what is right, what is wrong. So what I would like to tell them is that for some reason, for example, what studies I should undertake, should I to become a doctor, should I to become an engineer, or should I to become a painter? So whatever is your thinking, rational, or what is the job which you like, you are going to be a singer, so you like that job. So that one you develop it. You must know the difference between a profession and a hobby. So if you are talking about a profession, and if you want to choose a profession by your own thinking, by your own discussions, your own findings, if you find something good, I strongly would say go ahead with that rather than don't get carried away by what your other people are pressurizing you to do. Why? Because I want you to be successful. You can be successful only when you do something which you like and which you feel is important. Same thing is true for general thing also. Wherever you feel you are right, stick to it. In fact, the truthful, my own life itself I take that way. I believe that this is true, this is the way to do it. Difficulties were there, but I continued to think in that line. I never compromised anything. I was successful. So that way I feel you should do that. महोदय, अस्माभिः सह संवादार्थं बहुशः धन्यवादाः. Yeah, thank you so much, Richa. It's nice talking to you. सारगर्भितः ज्ञान विज्ञान संवलितश्च एषः विशेष संवादः वस्तुतः सत्प्रेरकः युवजनेभ्यः रिचे। सत्यं मन्ये अहं यत् ज्ञान विज्ञान द्वारा सन्तुष्ट मनसः अस्मदीय गीत संगीत प्रिय दर्शकाः समीहन्ते इदानीं गीतानुवाद स्पर्धान्तर्गतं प्रदत्तं गीतं स्मर्तुम्। मुदित मनाः दर्शकावली निश्चयेन वार्तावली पश्यति गीतानुवाद स्पर्धायां भागग्रहणाय अपि। अतः स्मार्यते सद्यस्तन स्पर्धा गीतम् एतत्। गीत गाता हूँ मैं, गुनगुनाता हूँ मैंने हंसने का वादा किया था कभी, इसलिए अब सदा मुस्कुराता हूँ मैं।
प्रिय प्रेक्षकाः, अस्य गीतस्य लयाश्रितानुवादः झटिति अस्मभ्यम् अस्ति प्रेषणीयः भवद्भिः। स्पर्धा निर्णय घोषणा च तदनु 20 दिनाङ्के एव करिष्यते। प्रिय वीक्षकाः, एतदपि स्मरन्तु यत् भारतस्य सुगौरवस्वरूपः प्रियः त्रिवर्णः अस्मदीय राष्ट्रध्वजः सदा हि उत्तुङ्गः भूयात्। तावत् अधुना गमनाय अनुमोदयन्तु भवन्तः। अतः स्वतन्त्रतायाः अमृत महोत्सवे संस्कृत स्वतन्त्रता दिवसयोः अवसरं स्मारं स्मारं संस्कृतध्वजम् अपि स्वकीये अन्तःकरणे वितन्वन्तु सर्वे इति कामयामहे वयम्। नमो नमः। जयतु भारत राष्ट्र में तज, जयतु भारत भाग्य।